ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुज्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चविंशे पाठे सर्वादौ तावत् अस्माभिः सुटितिथोः इत्यत्र कश्चन विशिष्टः विचारः पठितः। तत्र उक्तं यत् सुटा यासुट् न बाध्यते इति। कुतः तत्र तर्कः यः अस्माभिः पठितः सः एवं, यतोहि नाम उभयोः तत्र यौगपद्यत्वात् प्रवृत्तिः नास्ति। नाम यौगपद्येन प्रवृत्तिः नास्ति। नाम तत्र यासुट् लिङ्गः विहितः वर्तते, अपि च सुट् यः वर्तते सः तु तकारस्य थकारस्य च विहितः वर्तते। अतः एवं विषयभेदः अत्र वर्तते। विषयभेदः अस्ति इति कृत्वा एव प्रकृते नाम उभयोः कश्चन बाध्यबाधकभावः तत्र नास्ति इति। सम्यक्। तदनन्तरं तत्र लिङ्गस्सलोपो नन्त्यस्य इति सूत्रम् अस्माभिः पठितं। सार्वधातुकलिङ्गः अनन्त्यस्य सस्य लोपः स्यात् इति तस्य अर्थः दृष्टः। ततः भवयाससत् इत्यवस्थायां सकारद्वयस्यापि युगपत् तत्र निवृत्तिः कृता, नाम युगपत् लोपः कृतः इति। अपि च सार्वधातुकलिङ्गः एव सकारस्य तत्रापि अनन्त्यस्य लोपः एतेन लिङ्गस्सलोपोऽनन्त्यस्य इत्यनेन क्रियते इत्यपि अस्माभिः विशेषः तत्र स्मृतः पठितः। ततः अग्रे उक्तं सुटः श्रवणं तु आशीर्लिङ्गि, नाम सुट् यः वर्तते तस्य श्रवणं तु आशीर्लिङ् लकारे भवति इति। स्फुटतरं तु तत्राप्यात्मनेपदे, नाम इतोपि स्पष्टतया तस्य श्रवणम् आत्मनेपदे भवति इति। नाम तत्र आशीर्लिङ्गि तावत् भूयास्ताम् इत्यत्र सुटः श्रवणं भविष्यति, किञ्च तत्र आत्मनेपदे तु तत्र एधिशीष्ट इत्यादिषु तस्य इतोपि स्पष्टतया श्रवणं भविष्यति इत्यत्र व्याख्यायाम् उक्ताः विचाराः अपि केचन अस्माभिः श्रुताः। सम्यक्। तदनन्तरं भव यात् इत्यवस्थायां तत्र अग्रे अस्माभिः सूत्रं पठितम् अतो येयः इति। तस्य सूत्रस्य अर्थः दृष्टः। अतः परस्य सार्वधातुकावयवस्य या इत्यस्य इय इति भवति, नाम इय इति आदेशः भवति इति अस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। सम्यक्। ततश्च भवेत् इत्यस्य रूपस्य सिद्धिः कृता, यतोहि भव यात् इत्यवस्थायां या इत्यस्य इयादेशः कृतः। भव इय त, ततः आदुगुणः इत्यनेन गुणः कृतः। भवे यत्, तदनन्तरं यलोपः कृतः। भवे त्, यलोपो क्षन्तव्यः, लोपो वियोरवलि इत्यनेन ये लोपे सति भवेत् इति रूपं तत्र अस्माभिः साधितम्। एवं खलु। ततः अनन्तरम् अत्र कश्चन विचारः आरब्धः, नाम प्रत्युदाहरणविचारः आरब्धः। तत्र गतपाठस्य अन्ते व्याख्यात्रा आदौ तु उक्तं, गतपाठस्य अन्ते नाम अस्माकं क्रमे यः पाठः प्रवृत्तः तस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः लक्षिताः। तत्र किमुक्तं,
भवेदिति एतदनन्तरं पश्यन्तु। यलोपात् प्राक् हल्यादिलोपः संयोगादिलोपश्च न शङ्क्यः अन्तरङ्गत्वेन यलोपस्य पूर्वं प्रवृत्तेः इत्युक्तम्। अग्रे च संयोगान्तलोपस्य त्रैपादिकत्वेन असिद्धत्वाच्च इति भावः। संयोगान्तलोपः इति च यः सः तु त्रिपाद्याम् अन्तर्भवति अतः। तदनन्तरं तत्र अग्रे प्रत्युदाहरणविचारः आरब्धः वर्तते, दलप्रयोजनविचारः आरब्धः वर्तते। तत्र मूले पृष्टं सार्वधातुके किम् एवं खलु। तत्र व्याख्यात्रा उक्तं रुदादिभ्यः सार्वधातुके इत्यतः सार्वधातुके इत्यनुवृत्तिलभ्यं सार्वधातुकावयवस्य इति किमर्थम् एवं खलु। तत्र पूर्वमुक्तं खलु, नाम रुदादिभ्यः सार्वधातुके इत्यतः सार्वधातुके इत्यनुवृत्तम् अवयवषष्ठ्या विपरिणम्यते, नाम अवयवषष्ठ्या विपरिणामं स्वीकृत्य अत्र लभ्यते अस्माकं कृते। तत् कुतः उक्तं, तत् किमर्थम् उक्तं, तदेव अत्र व्याख्यात्रा तस्य नाम प्रश्नस्य अभिप्रायः बोधितः। नाम रुदादिभ्यः इत्यतः सार्वधातुके इति अनुवृत्त्या लब्धं यत् सार्वधातुकावयवस्य इति, नाम षष्ठ्यन्ततया विपरिणामः स्वीकृतः, तत्रापि अवयवषष्ठी आश्रिता, तत् नाम सार्वधातुकावयवस्य या इत्यस्य इय स्यात् इति कुतः उक्तं, तत्र किमपि प्रयोजनं स्वारस्यम् अथवा आवश्यकता काचिदस्ति वा न वा इति प्रश्नः। अस्य समाधानं तु अग्रे अस्माभिः करिष्यते। सैद्धान्तिकाः च विचाराः अत्र बहवः अस्माभिः अग्रे अधुना अत्र श्रोष्यन्ते। सम्यक्। एतावान् विषयः अस्माभिः तत्र गते पाठे पठितः। अयञ्च अस्माकं क्रमे भुवादिप्रकरणस्य 25 पाठः सम्पन्नः। अधुना तावत् भुवादिप्रकरणस्य अस्य अस्माकं क्रमे एषः तत्र 26तमः पाठः अग्रे भवति आरब्धः। समीचीनं। 26तमे पाठे अस्मिन् तत्र तदेव सार्वधातुके किम् इति यद् पृष्टं, सार्वधातुकावयवस्य या इत्यस्य इति यः तत्र अर्थः कृतः, तत् कुतः तद्विषये अस्माभिः अग्रे अत्र विद्यमानाः सिद्धान्ताः श्रोतव्याः वर्तन्ते। यद्यपि मूले तत्र उक्तं चिकीर्ष्यात् इति, तत्रापि आगच्छामः, परन्तु क्रमेणैव व्याख्याता यथा अग्रे नयन्नस्ति अथवा कथयन्नस्ति तेनैव क्रमेण अग्रे सरामः। कथयति भूयात् इत्यादौ एवं भूयात् किं कथयन्नस्ति, क्षणमेकम्, भूयात् इत्यादौ आशीर्लिङि आर्धधातुके अतः परत्वाभावादेव। आशीर्लिङि तत्र तस्य गुणः न भवति, तत्र शबेव न भवति वस्तुतः। कुतः? यतोहि आशीर्लिङः अग्रे आर्धधातुकत्वमपि वक्ष्यते। आर्धधातुके प्रत्यये परतः तु शप् न भवति, कर्तृर्थे सार्वधातुके प्रत्यये परतः एव शप् भवति, तत्र तु शप् न भवति। अतः आर्धधातुकलकारः आर्धधातुकलकारत्वेन तत्र अग्रे लिङ् अस्माभिः पठिष्यते, एवं किल। तर्हि लोटि अपि शप् पठितः, अतः लोट् अपि तत्र सार्वधातुकलकारः भवति। सम्यक्। इदानीं च अस्माभिः लिङ्लकारः पठ्यमानः वर्तते।
विधिलिङ् तु सार्वधातुकलकारः भवति इति वक्तुं शक्यते। आशीर्लिङ्लकारः तत्र आर्धधातुकलकारत्वेन स्वीकर्तव्यः। तद् अनुपदमेव अग्रे वक्ष्यते। भवतु प्रकृतमनुसरामः। कथयति भूयात् इत्यादौ आशीर्लिङि आर्धधातुके अतः परत्वाभावादेव, नाम शबेव न भवति, शब् न भवति यदि तर्हि तत्र गुणः अपि न भवति, अवादेशः न भवति। सम्यक्। भव नाम शपः अकारः नाम विकरणसहितस्य तत्र अकारान्तत्वमेव न लभ्यते। अतः परतः तत्र या इति न लभ्यते एव खलु। कथयति अतः परत्वाभावादेव इयादेशाभावसिद्धेः, नाम या इत्यस्य इयादेशः न भवत्येव खलु। सार्वधातुकग्रहणानुवृत्तिर्व्यर्था इत्याशयः। नाम तर्हि सार्वधातुके इत्यतः सार्वधातुके इत्यस्य सार्वधातुकावयवस्य इत्येवं रीत्या तत्र परिवर्तनं विधाय तस्य अनुवृत्तिस्वीकारः अत्र अनपेक्षितः। यतोहि इयादेशस्य निवृत्त्यर्थं खलु भवद्भिः तत्र सार्वधातुकावयवस्य इत्येवं रीत्या अर्थः क्रियमाणः वर्तते, वा न वा? अतः नाम एषा नाम अनुवृत्तिः अत्र वैयर्थ्यं भजते, व्यर्था अस्ति इति आशयः। नाम इति तत्र आशयो भवति प्रश्नस्य। परन्तु तथा न, अत्र प्रयोजनम् अस्ति। प्रयोजनम् अत्र कदाचित् स्फुटतया न दृश्येत, क्व भवेत् इत्यादिषु। परन्तु यत्र अस्ति तत्रत्यम् उदाहरणं पुरतः उपस्थाप्य कथयति किं चिकीर्ष्यादिति इत्युक्तं खलु। तत्र पश्यन्तु मूले चिकीर्ष्यात्। तर्हि कथमत्र प्रयोजनं वर्तते? सार्वधातुकावयवस्य या इत्यस्य इति कथनस्य अथवा सार्वधातुके इति अनुवृत्तेः स्वीकारस्य यस्माच्च सार्वधातुकावयवस्य इति अर्थः अस्माभिः लब्धो वर्तते। एवं खलु। तर्हि तत्र कथयति क्रियधातोः सन्नन्तात् आशिर्लिङि। क्रियधातोः सन् प्रत्ययः यदि क्रियते तत्र सनि परतः चिकीर्ष इति सनादिः धातुः सिद्धः भवति, सन्नन्तः धातुः सिद्धः भवति। कृ स एवं खलु। तत्र तदेव नाम सनः इडागमस्तु न भवति। कृ कृ स कर कृ स च कृ स एवं किल। ततश्च इत्वम् इत्वादीनि कार्याणि अत्र भवन्ति। चिकीर्ष चिकीर्ष इति लभ्यते, षत्वं भवति चिकीर्ष। तद् वयं विस्तरेण अग्रे पठिष्यामः, क्व सन्नन्तप्रकरणे। सद्यः तत्र चिकीर्ष कीर्ष इति की इति इककारोऽत्र वर्तते, ईकारः कुतः आगतः इति किञ्चित् प्रक्रियायाम् अहं विस्मरणं प्राप्नुवन्नस्मि, अग्रे ज्ञास्यते। परन्तु अत्र यावदपेक्षितं तावत्तु यः कोऽपि अवगन्तुं शक्नोति। क्रूधातोः सन्नन्तः प्रयोगः चिकीर्ष इति भवति, तावदेव। तदेव च अत्रत्य विचाराय पर्याप्तम् अस्ति। तदेव व्याख्यात्रापि तावदेव उक्तमस्ति। पश्यन्तु क्रीधातोः क्रियधातोः, क्रिया अर्थात् डुक्रियकरणे क्रियधातोः सन्नन्तात्, नाम कीदृशात् क्रियधातुः, कीदृशः क्रियधातुः अपेक्षितः? सन्नन्तः क्रियधातुः अपेक्षितः। सन्नन्तात् आशीर्लिङि, नाम आशीर्लिङ्लकारः परतः भवति। तिबादौ चिकीर्षयात् इति अस्ति, नाम लिङः स्थाने तिप् इति प्रत्ययः भवति। आशीर्लिङः विषयः इति चेत् अयं तु आर्धधातुकसंज्ञकः भवति, अग्रे वक्ष्यते। लिङाशिषि इत्यनेन। अथ चिकीर्षयात् नाम तिबादु आदिशब्देन तत्र यासुडागमः अपि भवति। यासुड् परस्मैपदेषु धात्वम् इच्छा इत्यनेन यासुडागमः चिकीर्षयात्
इति लभ्यते। एवं खलु कथयति इति स्थिते अतो लोपः इत्यकारलोपे एवं किल। नाम जिगीर्ष इत्यत्र यः अकारः अन्ते वर्तते तस्य लोपः भवति वा न वा। तर्हि चिकीर्षयात् कथयति चिकीर्षयात् इति रूपं, नाम इदं रूपं सिद्धं भवति इति तु रूपसिद्धिः सामान्यतया उक्ता, विशेषेण तु सन्नन्तप्रकरणे ज्ञास्यते इत्युक्तमेव। अस्तु, अग्रे कथयति तत्र अतोयेयः इत्यत्र सार्वधातुकग्रहणानुवृत्तौ नाम सार्वधातुकग्रहणस्य अनुवृत्तिः यदि तत्र न क्रियेत, सार्वधातुके इति पदस्य अनुवर्तनं यदि तत्र न कुर्मः तर्हि कथयति चिकीर्षयात् इति स्थिते अतोयेयः इति इयादेशे आदगुणे यलोपे चिकीर्षेत् इति स्यात्। यथा भवेत् इति रूपं साधितम् इयादेशे सति तद्वत् प्रकृतेपि चिकीर्षेत् इति स्यात्। यतोहि सार्वधातुकावयवस्य या इत्यस्य इय इति आदेशः भवति इति निर्बन्धः न भविष्यति। कदा? सार्वधातुके इत्यस्य अनुवृत्त्यभावे। यदा तु सार्वधातुके इत्यस्य अनुवृत्तिः स्वीकृता ततः सार्वधातुकावयवस्य इति अर्थः यदा कृतः तदा तु प्रकृते लिङ् तु आर्धधातुकः वर्तते, अतः आर्धधातुकस्य यः या तस्य स्थाने इय इति आदेशः न भवति। भवेत् इतिवत् चिकीर्षेत् इति अनिष्टं रूपम् आशीर्लिङ्गे न भवति, अपि तु चिकीर्ष्यात् इत्येव रूपं तत्र आशीर्लिङ्गे अपि भवति इति भावः। एतदर्थं सार्वधातुके इति अपेक्षितम्। तदेव च अग्रे कथयन् अस्ति सार्वधातुकग्रहणानुवृत्तौ तु न दोषः, नाम यः कोऽपि दोषः तदा तु नास्त्येव। कुतः? आशीर्लिङ्गादेशस्य तिङः लिङ्गाशिषि इति आर्धधातुकतायाः वक्ष्यमाणत्वादिति भावः। आशीर्लिङ्गि यः लिङ्गः आदेशः उच्यते तस्य तिङ् रूपस्य आदेशस्य आर्थधातुकत्वम् उच्यते। केन? तदेव अग्रे लिङ्गाशिषि इति पठिष्यते। अतः इ आदेशः न प्रवर्तते। अतः सार्वधातुके इत्यस्य अत्र अनुवर्तनं स्वीक्रियते इति भावः। समीचीनम् इत्यस्ति विषयः। एतदर्थं सार्वधातुके इति स्वीकर्तव्यम्। परन्तु एतावता अयं विचारः सामान्यतया सम्पन्नः, विशेषतया अत्र इतोपि कश्चन पूर्वपक्षः श्रोतव्यः आदौ, तदनन्तरं तस्यापि निरासः कर्तव्यः अस्ति। नाम अन्योपि विचारः अत्र, नाम एतत् सम्बद्धः एव विचारः इतोपि अत्र वर्तते इति भावः। कथयति ननु आशिषि लिङि चिकीर्षयात् इति स्थिते नित्यत्वात् अतोलोपः इति अकारलोपे सति, अतोलोपः इत्यनेन अकारलोपः कृतः खलु अस्माभिः चिकीर्ष्यात् इत्यत्र। एवं खलु कथयति अतोलोपः इति अकारलोपे सति अतः परत्वाभावादेव, नाम चिकीर्ष इत्यत्र षकारोत्तरवर्ती यः अकारः तस्य लोपः कृतः। तर्हि अतः परत्वं नास्ति यस्य कस्य यात् इत्यत्र विद्यमानः यासुटः या इति यः वर्तते तस्य। एवं खलु तत्र यासुटः सकारस्य तल्लोपादिकं तु पूर्ववदेव सम्यक्। कथयति अतोलोपः इति अकारलोपे सति अतः परत्वाभावादेव, नाम अकारात् परत्वम् अत्र न लभ्यते इति कृत्वा
अतो येयः इत्यस्य अप्रवृत्तेः। नाम अतो येयः इति प्रवृत्तिं न भजते खलु। अतो लोपः इत्यनेन अकारस्य लोपः यदा कृतः तर्हि अकारान्तता एव न लभ्यते। अकारान्तात् परतः या न तिष्ठति। य इत्येतस्मात् परतः तत्र या भवति तर्हि तु तत्र इ इति आदेशः न स्यात्। तदर्थं तु अकारान्तत्वम् अपेक्षितं या इत्यस्मात् प्राक्तनस्य भागस्य। वा न वा? कथयति तत्र नाम अप्रवृत्तेः कथयति तत्र सार्वधातुकग्रहण अनुवृत्तिः व्यर्था एव। नाम अतः पुनरपि सार्वधातुकग्रहणस्य अनुवृत्तिः तत्र व्यर्था एव अस्ति, प्रयोजनं नास्ति। एवं खलु। कथयति इत्यत आह नाम अतः आह अतः कथयति किम् मध्येपवादन्यायेन ह्यतो लोप एव बाध्येत इति मूले पश्यन्तु। मध्येपवादन्यायेन हि अतो लोपः एव बाध्येत। एकः न्यायः अस्ति मध्येपवादाः पूर्वान् विधीन् बाधन्ते न तु उत्तरान् इति। अतः तस्य प्रकृते कथं प्रवृत्तिः वर्तते, कः मध्ये अपवादः वर्तते, कयोः च मध्ये वर्तते इत्येतस्मिन् विषये तत्र अग्रे पठनीयम् अस्ति। तत्र उच्यते षष्ठस्य चतुर्थे पादे अतो लोपः इति सूत्रं। सम्यक्। ततः कथयति सप्तमस्य द्वितीये पादे अतो येयः इति सूत्रं। सम्यक्। तर्हि प्रथमतया किं सूत्रं वर्तते, अतो लोपः। ततः अनन्तरं किं सूत्रं वर्तते, अतो येयः। नाम अष्टाध्याय्याः क्रमे मध्ये अव्यवहितानि यानि सूत्राणि वर्तन्ते, परन्तु सूत्राणाम् अन्तःसम्बन्धवशात् एतस्य पूर्वत्वम् एतस्य परत्वं वा ज्ञेयम्। तर्हि अतो लोपः इति षष्ठं वर्तते। तत्रापि साप्तमिकं सप्तमाध्यायेपि द्वितीयपादे अतो येयः भवति। सद्यः एव अस्माभिः सूत्रं पठितं वर्तते। सम्यक्। कथयति सप्तमस्य चतुर्थे पादे नाम तस्यैव सप्तमस्य चतुर्थः पादः वर्तते। तत्र सूत्रं भवति अतो दीर्घो यञ् इति। कथयति सप्तमस्य चतुर्थे पादे तु अतो दीर्घो यञ् इति सूत्रम् इति स्थितिः। नाम तत्र तत्सूत्रं वर्तते। एवं खलु। कथयति तत्र आशीर्लिङि आर्धधातुके नाम एतावता विवरणेन इदं ज्ञातं खलु पूर्वं किं वर्तते, मध्ये किं वर्तते, अनन्तरञ्च किं वर्तते। पूर्वम् अतो लोपः वर्तते, मध्ये अतो येयः वर्तते, अनन्तरम् अतो दीर्घो यञ् इति अस्ति। मध्ये अत्र अपवादभूतः वर्तते अतो येयः। न्यायः च कथं वर्तते, मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते न तु उत्तरान्। तर्हि अतो येयः इति मध्ये अपवादः वर्तते, सः अतो लोपः इत्यस्य बाधकः भवति, न तु अतो दीर्घो यञ् इत्यस्य। सम्यक्। कथयति तत्र नाम किमर्थमिदमुच्यमानं वर्तते, सर्वमपि इदं सार्वधातुकेत्यस्य अनुवर्तनमत्र अपेक्षितमेव इत्यस्य साधनाय खलु। अतः कथयति अग्रे कथयति तत्र आशीर्लिङि आर्धधातुके चिकीर्षयात् इत्यत्र आशीर्लिङ्गः आर्धधातुकत्वं भवति, तदग्रे पक्ष्यति इति उक्तमेव खलु। चिकीर्षयात् इत्यत्र अल्लोपप्राप्त्या अल्लोपस्य प्राप्तिः जायते। अतः विधिलिङि तु नाम विधिलिङ्गलकारे तु भवयात् इत्यत्र किमुक्तं पुनः पश्यामः। आशीर्लिङि आर्धधातुके चिकीर्षयात् इत्यत्र अल्लोपप्राप्त्या केन अतो लोपः इत्यनेन प्राप्तिः भवति। विधिलिङि तु भवयात् इत्यत्र अतो दीर्घप्राप्त्या अतो दीर्घो यञ् प्राप्त्या च यादेशस्य निरवकाशत्वेन
नाम तर्हि इयादेशेन क्व गन्तव्यम्? इयादेशस्तु न क्वापि भविष्यति। भवयात् इत्यत्र परत्वात् अतो दीर्घो हि इत्यपि प्राप्तं भवति खलु। कथयति निरवकाशत्वेन बाध्यसामान्यचिन्ताम् आश्रित्य, एवं खलु। बाध्यपरा या सामान्यं चिन्तनं वर्तते, तत् चिन्तनम् अथवा तां चिन्ताम् आश्रित्य अपवादतया तेन, नाम तेन अपवादतया अन्यतरस्मिन् बाध्ये सति, तेन नाम केन? अतो येय इत्यनेन अन्यतरस्मिन् बाध्ये सति, नाम उभयोः मध्ये अन्यतरः यः वर्तते तस्य कस्यचित् बाधः कर्तव्यः एव खलु। नाम कः? अतो लोपः वा अथवा अतो दीर्घो ञञ। तर्हि तत्र उच्यते किम्? अतो लोपः इत्यस्य बाधः कर्तव्यः वा अतो दीर्घो ञञ इत्यस्य बाधः कर्तव्यः वा? तत्र परिभाषा उच्यते का? मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते न तु उत्तरान्। तर्हि मध्यस्थः अयम् अपवादः वर्तते। तर्हि कथयति इति न्यायेन अतो लोपः एव बाधमर्हति। नाम अतो लोपः इत्यस्य एव बाधो भवति इति, एवं खलु। कथयति च न तु अतो दीर्घो ञञ इत्यर्थः, एवं खलु। कथयति एवञ्च आर्धधातुके चिकीर्षयात् इति स्थिते अतः परत्वात् इयादेशः प्रसज्येत इति अतिव्याप्तिः स्यादिति स्थितम्, एवं खलु। चिकीर्षयात् इत्यत्र अतः परत्वात् कः? या इति अस्ति। एवं खलु। तस्य इयादेशः स्यात् कुतः? मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते न तु उत्तरान्। अतो लोपः इत्यस्य यदि बाधः जातः तर्हि प्रकृते इयादेशस्य एव प्रवृत्तिः स्यात् इति अतिव्याप्तिः, एवं खलु। अलक्ष्ये लक्षणस्य प्रवृत्तिः अतिव्याप्तिः, एवं खलु। अथवा लक्ष्ये लक्षणस्य अनिष्टा व्याप्तिः अतिव्याप्तिः स्यादिति स्थितम्, एवं खलु। अत्रैव भवन्तः परिहारं शृण्वन्तु। यदि तत्र सार्वधातुकावयवस्य इत्युक्तं तर्हि तु अतो येयः इत्यस्य प्रवृत्तिरेव नास्ति चेत् अतो लोपः इति आगत्य प्रवृत्तिमर्हति। सम्यक्। इति अतिव्याप्तिः परिह्रियते। अव्याप्तिविषये पश्यन्तु अग्रे। कथयति एवञ्च अव्याप्तिः अपि इत्याह, नाम अव्याप्तिरपि भवति। कथम्? अतः परस्य इयादेशविधौ सार्वधातुकग्रहणाननुवृत्तौ, नाम सार्वधातुकग्रहणस्य अत्र अनुवृत्तिः न क्रियते यदि विधिलिङ्क्तिपि सार्वधातुके भवयात् इति स्थिते, अत्र तु सार्वधातुकत्वमस्ति एव लिङ्गः। सम्यक्। अतः भवयात् इति स्थिते इयादेशं परत्वात् बाधित्वा अतो दीर्घो ञञ इति ञयादौ सार्वधातुके परे अतो विधीयमानः दीर्घः स्यात्, एवं खलु। यदि सार्वधातुकम् इत्यस्य अनुवृत्तिः अत्र न स्वीकृता। अतो दीर्घो ञञ इति तु यदि प्रवृत्तं तर्हि तु तत्र भवयात् इत्यवस्थायां भवेत् साधितं खलु। भवयात् इत्यवस्थायां भवायात् इति अनिष्टं रूपं भविष्यति। अतः अत्र अव्याप्तिः भविष्यति। कस्य? अतो दीर्घो क्षन्तव्यः अतो येयः इत्यस्य। परन्तु अत्र अव्याप्तिः न भवतु, व्याप्तिः भवतु। एतदर्थं व्याप्तिदोषपरिहाराय तत्र सार्वधातुके इत्यस्य ग्रहणं कर्तव्यं। तदेव कथयति अग्रे। ततश्च अतः परत्वाभावात् इयादेशः न स्यात् इति अव्याप्तिः स्यात् इत्यर्थः।
नाम अतो दीर्घो ञ इत्यस्य यदि प्रवृत्तिः जाता तर्हि तत्र तु दीर्घः वर्तते, सः आकारः वर्तते। अतो दीर्घो ञ इत्यत्र तपरकरणं कृतं वर्तते, ह्रस्वः अकारः न लप्स्यते। ह्रस्वः अकारः यदि न स्यात् तर्हि ततः परतः तत्र दीर्घो नाम इ आदेशः न भविष्यति। सम्यक् तदेव अग्रे कथयति। न च इयादेशस्य निरवकाशत्वात् दीर्घबाधकत्वं शङ्क्यम्। एवं खलु, नाम इयादेशः यः वर्तते तस्य तु निर्वकाशत्वं न भवति, निर्वकाशत्वं भवति, अन्यत्र अवकाशत्वमेव न भवति। अतः तो दीर्घो ञ इत्यस्य अपवादत्वेन एव इयादेशेन अत्र प्रवर्तनीयम् इति न शङ्क्यं। कुतः? चिकीर्ष्यात् इत्यादि चिकीर्ष्यात् इति आर्धधातुके दीर्घप्राप्तियोग्ये इयादेशस्य सावकाशत्वादिति भावः। नाम तत्र चिकीर्ष्यात् इत्यत्र तु तत्र तस्य सावकाशत्वम् अस्ति एव खलु। अतः अतो दीर्घो ञ इत्यनेन अतो येयः इत्यस्य बाधः भविष्यति। अव्याप्तिदोषः पुरतः आगमिष्यति। भवयात् इत्यादिषु दीर्घस्य प्रवृत्त्या पुनः इयादेशः न भविष्यति। अतः किं कर्तव्यं? तत्र सार्वधातुके इत्यस्य अनुवर्तनं स्वीकर्तव्यम् इति एतावान् आशयः वर्तते। मूले यद् इदम् उक्तं किं मध्ये अपवादन्यायेन अतो लोपः एव बाध्येत भवेत् इत्यादौ तु परत्वात् दीर्घः स्यात् तदिदम् उभयमपि नापेक्षितम्। अतः तदस्य उभयस्यापि प्रवृत्तिः अत्र न भवतु। एतदर्थं सार्वधातुके इत्यस्य अनुवर्तनम् अत्र स्वीकर्तव्यमेव। सार्वधातुके इति एकं यदि स्वीकृतं तर्हि सर्वविधम् अपि तत्र नियन्त्रणं भवति। वा न वा? तर्हि इयादेशः भवति तावदेव। इयादेशे सति तत्र न तु अल्लोपः वर्तते, न च अतो दीर्घो ञ वर्तते। भवेत् इति रूपं निर्विघ्नं सिद्धं भवति इति एते सिद्धान्ताः अत्र विशिष्टाः सन्ति उक्ताः। यत्र किञ्चित् गभीरस्य चिन्तनस्य सोपानशः करणस्य अपेक्षा वर्तते, अथवा सोपानशः गभीरस्य चिन्तनस्य अपेक्षा भवति। क्रमशः नाम किञ्चिदत्र आशीर्लिङ्गः अपि प्राक्परिचयः अपेक्षितः तावदेव। नाम लिङ्गाशिशि इत्यनेनस्य आर्धधातुकत्वं भवति इति तावदेव। सन्नन्तस्य चिकीर्ष्यात् इत्येतस्य तु चिकीर्ष इति यः नाम इति सन्नन्तः यः धातुः वर्तते तस्य तु विस्तरेण परिचयः अपेक्षितः इति नास्ति, परन्तु सामान्येन वा तस्यापि परिचयः अस्माकम् अपेक्षितः एव भवेत्। सम्यक्। इत्येवं रीत्या भवेत् इति एकं रूपम् अत्र सिद्धं भवति। सम्यक्। ततः अग्रे इदानीं गन्तव्यं वर्तते। तत्र कथयन्नस्ति नाम व्याख्याता इङ्गितं कुर्वन्नस्ति। नाम वयं विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनस्य एतावता क्रियापदं साधितवन्तः स्मः। भवेत् द्विवचने कथयति भवेताम् इति। सम्यक् कथयति। तसः तामादेशे नाम भू तस् भू तां केन तामादेशः केन लोटो लङ्वत् इत्यत्र लङ्वतभावं कृत्वा तस्थस्थमिपान्तान्तं तामः इति खलु पठितं तेन। ङितामेव च तद्भवति। अतः एव लोटः लङ्वत् तत्र कृतं, लङ्वद्भावः यदा कृतः तदा तस्मिन्नपि ङित्वं प्रविष्टं। सम्यक् कथयति। तसः तामादेशे शपि गुणे भू तान् भो ताम् अवादेशे
भव तां भवतां यासुडागमे भवयास्तां सुटि सकारद्वय नाम सुटि भवयाससतां यतोहि तकारः परतः वर्तते सकारद्वयलोपे भव यातां या इत्यस्य इयादेशे केन अतो येयः इत्यनेन भव इय ताम् आदगुणे भवेय तां यलोपः लोपो विवर्बलि इत्यनेन यकारस्य च लोपे सति भवेताम् इति रूपं तत्र सिद्धं भवति एवं किल। अग्रे कथयति अथ लिङो झोन्तः इति प्राप्ते नाम लिङ् यः वर्तते तस्य स्थाने झ प्रत्ययः झ इति तु न भवेत् झि इति भवेत्। अतः मम पुस्तके एव लेखनदोषः अस्ति। यदि भवतामपि अस्ति तर्हि सम्यक् कुर्वन्तु, यदि नास्ति तर्हि तु क्लेशः नास्ति। कदाचित् लेखनदोषकारणात् इदं टङ्कणादिदोषकारणात् एतादृशं मध्ये मध्ये जायते। यतोहि आत्मनेपदप्रसङ्गः तु नारब्धः एव एतावता परस्मैपदप्रसङ्गः एव बहुधातुः परस्मैपदी धातुः वर्तते। अतः सम्यक् कथयति अथ लिङः झि नाम बहुवचने भूझि झोन्तः इति प्राप्ते झोन्तः इत्यस्य प्राप्तिः जायते परन्तु झोन्तः अत्र नापेक्षितः। अतः अत्र सूत्रमारभ्यते किम् झेर्जुस् इत्यस्ति सूत्रम् अग्रे। सम्यक् सूत्रे द्वे पदे स्तः झेः इत्येकं पदं वर्तते जुस् इति च पदान्तरं वर्तते। समीचीनं। तत्र झेः इति षष्ठीविभक्तेः एकवचनं भवति जुस् इति च प्रथमाविभक्तेः एकवचनं भवति। एवं किल आहत्य द्वे पदे अस्मिन् सूत्रे भवतः व्याख्याता कथयति लिङः सीयुट् इत्यतः लिङः इत्यनुवर्तते। यद्यपि लिङः सीयुट् इति सूत्रम् अग्रे पठिष्यते अस्माभिः आत्मनेपदपक्षे आत्मनेपदप्रत्ययविधानसन्दर्भे कथयति इत्यतः लिङः इत्यनुवर्तते। अस्तु तदाह लिङो झेरिति नाम सूत्रार्थः द्रष्टव्यः मूले। कथयति लिङः झेः जुस् स्यात्। अयम् अनेकाल् आदेशः अतः समग्रस्य झि इत्यस्य स्थाने भविष्यति। तदेव कथयन्नस्ति व्याख्याता अग्रे अनेकाल्त्वात् सर्वादेशः। का स्थितिः लब्धा लप्स्यते स्थितिरपि परन्तु स्थितिः वक्तुं शक्यते का भू जुस् अग्रे कथयति ज इदिति मूले उक्तं खलु ज इत् नाम जः इत् नाम जकारः यः वर्तते तस्य इत् संज्ञा भवति। जुसि जकारः यः वर्तते सः चुटु इत्यनेन इत् संज्ञां प्राप्नोति। तदेव कथयति अग्रे जुसः स्थानिवत्वेन प्रत्ययत्वात् चुटु इति जकारः इत् संज्ञकः इत्यर्थः। तस्य इत् संज्ञा भवति। अतः तत्र तस्य उस् इति अवशिष्यते। तदेव च कथयति अग्रे उसि शपि नाम का स्थितिः जाता तर्हि भू उस् शप् केन कर्तृशप् इत्यनेन भू शप् उस् भू उस् इति अर्थः। गुणे भो उस् गुणः केन सार्वधातुकार्धधातुकयोः। अवादेशे कस्य स्थाने अवादेशः ओकारस्य स्थाने भव उस् यासुटि यासुट् भवति का स्थितिः भव यास उस् सकारलोपे केन लिङस्य लोपो नन्त्यस्य भव या उस्
तदेव कथयति भवया उस् इति स्थिते नाम अस्याम् अवस्थायाम् इयादेशं बाधित्वा एवं खलु या इत्यस्य स्थाने इयादेशः प्राप्तः केन अतो येयः तस्य निमित्तानि अत्र वर्तन्ते अतः प्राप्तः कथयति पररूपप्रवृत्तिं शङ्कितुम् आह नाम पररूपं स्यात् एकं सूत्रं वर्तते तेन तस्य सूत्रस्य प्रवृत्तिः अत्र स्यात् इति शङ्कितुमाह नाम तां शङ्कां कर्तुम् अत्र नाम शङ्काव्याजेन अग्रे सूत्रम् कथयन्नस्ति अग्रिमं सूत्रं यद्यपि तस्य सूत्रस्य अत्र प्रवृत्तिः नास्ति प्राप्तिरेव वर्तते तावदेव तस्य प्राप्तेः प्रवृत्तेः शङ्कामात्रं क्रियते पश्चात् तन्न अत्र भवति इति तस्य निवारणं करिष्यते यत्नेन सिद्धान्तानां च पठनेन एवं किल कथयति पररूपप्रवृत्तिं शङ्कितुमाह किमाह सूत्रमस्ति अग्रे तच्च वर्तते एवं कथम् उस्य पदान्तात् षष्ठं सूत्रं भवति प्रथमः पादः अस्ति तत्रापि षण्णवतितमं सूत्रमिदं भवति सम्यक् तत्र सूत्रस्य पदच्छेदं यदि पश्यामः तर्हि तत्र उसि इति प्रथमं पदं भवति सप्तमी विभक्तेः एकवचनान्तं भवति अपदान्तात् इति पञ्चम्यन्तं भवति पञ्चमी विभक्तेः एकवचनान्तं भवति सम्यक् आहत्य द्वे पदे अस्मिन् सूत्रे भवतः सम्यक् अपदान्तात् इत्यत्र विग्रहः ज्ञेयः न पदान्तम् अपदान्तं तस्मात् अपदान्तात् इत्येवं रीत्या विग्रहः अत्र कार्यः अग्रे कथयति एकः पूर्वपरयोः इत्यधिकृतं नाम इत्यस्य अधिकारः अत्र वर्तते सम्यक् कथयति आद्गुणः इत्यस्मात् आत् इत्यनुवर्तते एङि पररूपम् इत्यस्मात् पररूपम् इति तदाह अपदान्तात् इति सूत्रार्थः द्रष्टव्यः मूले अपदान्तात् अवर्णात् उसि परे पररूपमेकादेशः स्यात् एवं खलु कथयति उसि यः अच् उकारः तस्मिन् परतः इत्यर्थः इति अर्थः तत्र विवक्षितः वर्तते कथम् इको यणचि इत्यतः अचि इत्यनुवृत्तेः नाम ततः अचि इत्यपि अनुवर्तते इति समग्रम् उस् इत्येव तत्र पूर्वरूपत्वं प्राप्नोति इति न उसि यः उकारः सः स च अर्थः इको यणचि इत्यस्मात् अचि इति स्वीकृत्य निर्वाह्यते यथा अमिपूर्वः इत्यत्र अकोम्यचि परतः पूर्वरूपं भवति इति तत्र उच्यते खलु अतः एवं खलु कथयति यद्यपि उसः कृत्सनस्य अग्रे कश्चन विचारः अस्ति आं तर्हि सूत्रार्थः ज्ञातः खलु का स्थितिः आसीत् अस्माकं भव उस् नैव भवया उस् इति स्थितिः आसीत् तस्यां पूर्वरूपं प्राप्तम् अस्ति पूर्वरूपं यदि प्राप्तं तर्हि भवयुस् इति स्यात् एवं खलु कथयति अग्रे यद्यपि उसः कृत्सनस्य आकारस्य च यद्यपि उसः कृत्सनस्य आकारस्य च नाम कृत्सनस्य सत्यम् आकारस्य च इत्येवं नाम आक्व अस्ति भवया उस् इत्यवस्थायां पश्यन्तु भवया इत्यत्र यकारात् परतः आ अस्ति अग्रे च उस् अस्ति सम्यक् अतः कथयति कृत्सनस्य नाम समग्रस्य आकारस्य च नाम आ उस् इत्यनयोः उस् इति एकादेशे अपि नाम उस् इति एकादेशः भवति रूपं तुल्यम् एवं खलु उस् इति आदेशं कुर्मः भव युस् इति भविष्यति
ततः ईयादेशे सति भवेयुः इति रूपं साधयितुं शक्यते इति भावः अस्य। कथयति नाम एकादेशे रूपं तुल्यम्। एवं खलु अग्रे गच्छति। तथापि अकः सवर्णे दीर्घः इत्यादौ उत्तरत्र अचि इत्यस्य अचि इत्यस्य आवश्यकम् अत्रापि अनुवर्तते इति बोध्यम्। अचि इति आवश्यकं नाम अचि इति पदम् आवश्यकं वर्तते। क्व अकः सवर्णे दीर्घः इत्यत्र, अतः तस्य अनुवर्तनम् अत्रापि स्वीकृतमिति भावः। एवं खलु। यतोहि कृत्सनः उसः कृत्सनस्य इदानीं प्राक्पङ्क्तिं पुनः पठामः इतोपि स्पष्टता भविष्यति। तत्र किमुच्यते, यद्यपि उसः कृत्सनस्य नाम उस् यः वर्तते तस्य समग्रस्य कृत्सनस्य इति विशेषणं तत्र उसः वर्तते, न तु आकारस्य। नाम भव या उस् इत्यवस्थायां या इत्यत्र यः आ उस् इति च यः वर्तते, अत्र उस् इत्यस्य समग्रस्य आ इत्यस्य च इत्यनयोः द्वयोः पूर्वरूपं यदि क्रियते, क्षन्तव्यः, पररूपस्य विषयः अस्ति एषः, पूर्वरूपम् इत्यस्य विषयः नास्ति। पररूपं यदि क्रियते तर्हि परतः किम् अत्र परिगण्यते यदि उस् इति, तर्हि उस्सेव लप्स्यते पररूपत्वात्, वा न वा? तथापि इतः अपि अग्रे यत् सूत्रं वर्तते अकः सवर्णे दीर्घः, तत्र अचि इत्यस्य अनुवर्तनम् अपेक्षितं वर्तते इति कृत्वा तत्र अकः सवर्णे दीर्घः नाम इति कृत्वा तत् नाम अकः सवर्णे दीर्घः इत्यत्रापि अचि इत्यस्य अनुवर्तनम् अपेक्षते इति कृत्वा उस्यपदान्तात् इत्यत्र अचि इत्यस्य अनुवृत्तिः स्वीकर्तव्या। यद्यपि मूले तथा सूत्रार्थः न उक्तः। मूले तु किमुक्तम्, अपदान्तात् अवर्णात् उसि परे पररूपमेकादेशः स्यात् इत्येव उक्तं, परन्तु अत्र अचि इत्यपि स्वीकुर्मः इति व्याख्यातुः अभिमतम्। अनुवृत्तेः बाधः न भवतु, अग्रे अपि अचि इत्यस्य अनुवृत्तिः गच्छतु। अकः सवर्णे दीर्घः इत्यत्र च अचि कुतः इति अनुवृत्तिः कुतः अपेक्षिता, तच्च विचारः अस्माभिः पूर्वं विस्तरेण कृतः। सम्यक्। कथयति भिन्द्युरित्याद्युदाहरणम्। उस्यपदान्तात् इत्यस्य उदाहरणं कथयन् अस्ति। यदस्माभिः आरब्धं वर्तते भूया उस् इत्यवस्थायाम् अस्य प्राप्तिः या च चिन्तिता वर्तते, तत्र च यदुदाहरणं साधनीयं भवेयुः तदस्य उदाहरणं नास्ति। तत्र तु अस्य प्राप्तिः जाता वर्तते, सा च प्राप्तिः यत्नेन वारयिष्यते। वस्तुतः उदाहरणानि तु भिन्द्युः इत्यादीनि भवन्ति। भितिर्छेदने इति धातुः भवति, तत्र नाम भिति इति धातुः प्रायः, तत्र इदित्वात् नुम् भवति, भिन्द् इति लभ्यते, ततः परतः झि इति भवति, झेः जुस् भवति, भिन्द् उस् नैव, एवं नास्ति। अस्य रूपसिद्धिः सम्यक्तया एकवारं चर्चनीया भवेत्, यतोहि पररूपविषयः अस्ति खलु। अतः नाम तदेव विधिलिङ्गलकारस्य एव क्रियापदमिदं भवति। तदेव झेः जुस् विधीयते, भिद् जुस् यासुडागमः, भिद् या जुस् श्नम् इति भवति विकरणप्रत्ययः, भिनद् या जुस्, ततः श्नसोरल्लोपः इत्यनेन श्नमः यः अकारः वर्तते तस्य लोपः भवति। भिन्द या जुस्, जुसः उस् अवशिष्यते, भिन्द या उस्, सम्यक्। उस्य पदान्तात् इत्यनेन पररूपं भवति या उस् इत्यनयोः। किमायाति, भिन्द युस्, भिन्द्युस्, सस्य ऋत्वविसर्गे सति भिन्द्युः इति रूपं सिद्धं भवति। एवं खलु इति एतावान् अत्र विशेषो भवति। कथयति इति प्राप्ते, अस्य उदाहरणं तु सूचितम्, अन्यानि अपि उदाहरणानि अस्य अस्माभिः
बहूनि अग्रे पठिष्यन्ते, तानि अनुपदमेव अग्रे अस्माभिः ज्ञास्यन्ते। सम्यक् कथयन् अस्ति इति प्राप्ते, नाम इति प्राप्तिः जायते। कथयति प्रकृते प्राप्तिः जायते। बिन्दुः इति तु तस्य उदाहरणमस्ति एव, परन्तु प्रकृतेपि तस्य प्राप्तिः जायमाना अस्ति। कथयति भव या उस् इत्यत्र, नाम इति प्राप्ते इत्यस्य अर्थं कथयन् अस्ति। भव या उस् इत्यत्र आकारस्य उकारस्य चादगुणं बाधित्वा, भव या इत्यत्र यः आकारः वर्तते उस् इत्यस्य च यः उकारः वर्तते, अतः अत्र आदुगुणं बाधित्वा एकस्मिन् उकारे पररूपे प्राप्ते सति इत्यर्थः। नाम यः उकारः परतः वर्तते उ इति, तत्र पररूपं प्राप्यते, तथा चेत् भव युस् इति स्यात्। एवं खलु। कथयति सति च पररूपे या इत्यस्य अभावात्। एवं खलु। पररूपं यदि जातं तर्हि या इति तत्र न तिष्ठेत्। इदानीं युस् अस्ति। कथयति इय न स्यादिति मन्यते, नाम इय इति आदेशः, नाम अतो ये यः इत्यस्य प्रवृत्तिः न स्यात्, अतः पररूपमत्र नापेक्षितं वा न वा इति मन्यते। परत्वादिति, नाम एतादृशं दोषं मन्यते, पश्यति वा अत्र, अतः कथयति समाधानं परत्वात्। मूले उक्तं खलु परत्वात् नित्यत्वाच्च, इति प्राञ्चः, नैव परत्वात् नित्यत्वाच्च अतो येयः इति प्राञ्चः। एवं खलु। नाम प्राचीनैः इत्थम् अत्र समाधानम् उच्यते इति भावः। एवं किल। नाम परत्वात् नित्यत्वात् च इति तत्र उच्यते। एवं खलु। तदेव अग्रे कथयन् अस्ति पररूपापेक्षया इयादेशः परो नित्यश्च। उस्य पदान्तात् इति तु तत्र दृश्यते एव खलु। नाम षष्ठाध्यायस्य प्रथमपादस्य 96तमं सूत्रं वर्तते। अतो येयः इति तु सप्तमाध्याये वर्तते। परः अपि अस्ति, नित्योऽपि वर्तते। कृताकृतप्रसङ्गी नित्यः। कृते अकृते च प्रवृत्तेः, नाम पररूपं यदि क्रियते अथवा न क्रियते तथापि अतो येयः इत्येव तत्र प्रवर्तते। कथयति कृते पररूपे य इति एकदेशविकृतन्यायेन, नाम पररूपं यदि कृतं तर्हि किमवशिष्टं य खलु अवशिष्यते। कस्य? या इत्यस्य। तर्हि किम्? एकदेशविकृतमनन्यवत्। एवं खलु। य इत्यस्य एकदेशविकृतन्यायेन एकादेशस्य पूर्वान्तवद्भावेन वा पूर्वान्तवत्वेन वा अन्तादिवच्च इति अस्माभिः पठितमेव वर्तते। अतः एकादेशः यः वर्तते तस्य पूर्वान्तवद्भावं वा तत्र कुर्याम। पूर्वान्तवत्वेन वा इयादेशस्य निर्बाधत्वात्, नाम तत्र इयादेशः यः वर्तते सः तत्र निर्बाधः स्यात्, नाम प्रवर्तेत एव। एवं खलु। तर्हि परत्वात् वा नित्यत्वात् वा इयादेशः यदि प्रवृत्तः तर्हि तु तत्र उस्य पदान्तात् इत्यस्य प्रवृत्तिरेव न भवति। एवं खलु। कथयति ततश्च पररूपं बाधित्वा इयादेशे भवेयुः इति रूपम् इति प्राचीनाः मन्यन्ते इत्यर्थः। इति प्राञ्चः। प्राञ्चौ प्राञ्चः शब्दाधिकारे रूपसिद्धिः कृता अस्ति अस्य शब्दस्य। सम्यक्। प्राञ्च इत्यस्य इति प्राचीनाः विद्वांसः तथा मन्यन्ते इत्यर्थः।
परन्तु प्राचीनानाम् अस्मिन् प्रतिपादने नाम पररूपनिवृत्ति सत्यं पररूपनिवृत्त्यर्थं यः सिद्धान्तः अथवा या युक्तिः प्राचीनैः प्रदर्शिता तस्यां स्वारस्यं नास्ति, नाम प्राबल्यं नास्ति। अतः स्वकीयम् अभिमतम् इदानीं प्रस्तौति अग्रे। एवं खलु? तदेव अग्रे तदर्थं पक्षः उपस्थाप्यते आदौ, पूर्वपक्षः अथवा अवतरणिका अग्रिमस्य विचारस्य। एतावता प्राचीनानां मते अस्माभिः पररूपं परिहृतं वर्तते, तावदेव। एतेषां का दृष्टिः इति द्रष्टव्यं, नाम दीक्षितादीनां। कथयति, ननु पररूपम् अङ्गाधिकारस्थत्वाभावात्। एवं खलु? षष्ठाध्यायस्य प्रथमपादस्य 96तमं सूत्रं वर्तते। अङ्गाधिकारः कुतः आरभ्यते? षष्ठाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रं वर्तते। किम्? अङ्गस्य। अतः पररूपविधानम् अर्थात् उस्यपदान्तात् इति यद् वर्तते, अङ्गाधिकारस्थत्वाभावात्, नाम अङ्गाधिकारे नान्तर्भवति, अङ्गाधिकारे तस्य अन्तर्भावः नास्ति इति कृत्वा अङ्गानपेक्षत्वात् अन्तरङ्गत्वम्, अङ्गस्य अपेक्षां न करोति इति कृत्वा पररूपम् अन्तरङ्गं वर्तते। किं पररूपं? तद् उस्यपदान्तात्, अङ्गस्य अपेक्षां न करोति, अतः तस्य पररूपत्वं वर्तते। एवं खलु? कथयति, इयादेशस्तु आङ्गत्वात्। इयादेशः केन क्रियते? अतो येयः इत्यनेन क्रियते। सः तु अङ्गाधिकारे वर्तते। सम्यक्। आङ्गत्वात् प्रकृतिप्रत्ययो भयसापेक्षत्वात् बहिरङ्गः, तस्य अपेक्षाः अधिकाः वर्तन्ते। केनचन अङ्गेन भाव्यं यदि तत्र प्रकृतिः अपेक्षिता, प्रत्ययश्च अपेक्षिता। अतः एव यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इत्यनेन तत्र अङ्गत्वं सम्पन्नं भवति। अतः अधिकाः अपेक्षाः अतो येयः इत्यस्य वर्तन्ते। अतः सः बहिरङ्गः वर्तते। अयं तु अन्तरङ्गः वर्तते। कः? नाम इदं पररूपविधायकं शास्त्रम् अथवा सूत्रं किम्? उस्यपदान्तात्। सम्यक्। कथयति, ततश्च परान्नित्यात् अपि आदेशात् पररूपस्य अन्तरङ्गतया बलवत्वात्। एवं खलु पठितं किल अस्माभिः? परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः। तर्हि परशास्त्रं यद् वर्तते किम्? अतो येयः नित्यं वा भवतु, परन्तु तदपेक्षया अपि उस्यपदान्तात् इति अन्तरङ्गशास्त्रं वर्तते। एवं खलु? कथयति, तदेव नाम अन्तरङ्गतया बलवत्वात्, नाम अन्तरङ्गतया तस्य बलवत्वं वर्तते इति कृत्वा बलवत्वात् पररूपमेव इह स्यात् इति शङ्कते। नाम अत्र पररूपमेव स्यात् इति शङ्कते, इति शङ्कां करोति। किं? तथा यद्यपि इति मूले पश्यन्तु। यद्यपि अन्तरङ्गत्वात् पररूपं न्याय्यम्, अन्तरङ्गत्वात् तत्र पररूपमेव यद्यपि न्याय्यं, कथयति व्याख्याता, परिहरति, नाम परिहारं कथयति। तथापि नाम तिष्ठतु पररूपं तथापि न भविष्यति। तत्र प्राचीनेन यत्नः तु कृतः, परन्तु पूर्णतया न कृतः। पूर्णतया अहं करोमि इति भावः। तथापि इति, तर्हि तथापि इति नाम कथं तत्? तद् अग्रे समाधानं प्रकृते कथम् अस्ति उच्यमानम् इति एतद्विषयं वयम् अग्रिमे पाठे इतः अग्रे पठिष्यामः। अद्य तावत् तत्र यः पक्षः प्रकृते उपस्थापितः, यश्च विचारः सैद्धान्तिकः प्रकृते प्रचलति, अथवा यावदस्माभिः श्रुतं तावन्तं विषयं वयं दृढीकरिष्यामः। अग्रे सिद्धान्तश्रवणाय च सज्जाः भवामः। अत्रैव उपसंह्रियते, मङ्गलं क्रियते, मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिताः स्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे षड्विंशः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः तत्र भवद्भ्यः।